नन्दगोपसुतं देवीपतिं मे कुरुते नमः। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। ॐ ह्रीं कात्यायन्यै स्वाहा। ह्रीं श्रीं कात्यायन्यै स्वाहा। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये
पतिं मे कुरुते नमः। ॐ ह्रीं कात्यायन्यै स्वाहा। ह्रीं श्रीं कात्यायन्यै स्वाहा। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवी पतिं मे कुरुते नमः। हे गौरी शङ्करार्थाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। ॐ
नन्दगोपसुतं देवीपतिं मे कुरुते नमः। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। ॐ शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। ॐ ह्रीं कात्यायन्यै स्वाहा। ह्रीं श्रीं कात्यायन्यै स्वाहा। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये
कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। ॐ शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। ॐ ह्रीं कात्यायन्यै स्वाहा। ह्रीं श्रीं कात्यायन्यै स्वाहा। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः।
नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्थाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। विवाह हेतु मंत्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्थाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। देहि मे। ॐ शङ्कराय
नन्दगोपसुतं देवीपतिं मे कुरुते नमः। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा वंशकुरप्रियाणि कान्तकान्ता सुदुर्लभा। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। शङ्कराय सकलजन्मार्जितपापविध्वंसनाय पुरुषार्थचतुष्टयलाभाय च पतिं मे देहि कुरु कुरु स्वाहा। विवाहार्थं सूर्यमन्त्राः देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रलाभं च देहि मे। कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवीपतिं मे कुरुते नमः। ॐ ह्रीं कात्यायन्यै स्वाहा। ह्रीं श्रीं कात्यायन्यै स्वाहा। विवाहहेतुमन्त्राः ॐ कात्यायनि महामाये
कात्यायनि मन्त्राः कात्यायनि महामाये महायोगिन्यधीश्वरी नन्दगोपसुतं देवीपतिं